नमस्कारम् एवर्कं मन्त्राक्षरीलेखे स्वागतं देवीमाहात्म्यं षष्ठोऽध्यायः धूम्रलोचनवधः ऋषिरुवाच इत्यागर्ण्यवजो देव्या सोपूरिदः समाचष्टसमागम्य दैत्यराजाय विस्तरात् तस्य भूतस्य तद्वाक्यमागर्ण्यासुररा स क्रोधः प्राह दैत्यानामधिपं धूम्रलोजनं हे धूम्रलोजनाशु त्वं सैन्यस्य परिवारिदः तामानयबला दुष्टां केशकर्षणविह्वलां तत्परित्राणदः कश्चिद्यदीवोत्तिष्ठदे परः स हन्धव्योमरो वा यक्षो गन्धर्व एव वा ऋषिरुवाजः तेनाज्ञप्तस्तदशीघ्रं स दैत्योतुम्रलो जनः मृदषष्ट्यासहस्राणामसुराणां द्रुतं ययौ स दृष्ट्वा तां तदो देवीं तुं हिनाचलसंस्थितां जगदोश्चै मूलं शुम्भनिशुम्भयोः न चेत् प्रीत्याद्य भवति मर्तारमुपैष्यति ततो बलान्नयाम्यद्य केशाकर्षणविह्वलां देव्युवाचः दैत्येश्वरेण प्रहितो बलवान् बलसंवृद्धः बलान्नयसीमामेवं तदः किं ते करोम्यहं ऋषिरुवाचः इत्युक्तः सोऽभ्यदावर्ता मसुरो धूम्रलो जनः हुङ्गारेणैव भस्मा सा चकाराम्बिका तदः दक्रुद्धं महासैन्यमसुराणां तदाम्बिका ववर्षसायकै तीक्ष्णैस्तथा शक्तिपरश्वदैः ततो दुदषडः कोपात् कृत्वा नादं सुभैरवम् पातासुरसेनायां सिंहो देव्या स्ववाहनः कांश्चित् करप्रहारेण ना दैतानास्येन ना चापरान् आक्रान्त्या चादरेण जगानः समः कोपाञ्जित् पाडयामास केसरी तथा तलप्रहारेण स्वीकृतवान् पृथक् विश्चिन्नबाहुशिरसः कृदास्तेन तथा भरे पभौ च रुधिरं कोष्ठादन्येषां दुदकेसरः क्षणेन तद्बलं सर्वं क्षयं नीदं महात्मना तेन केसरिणा देव्यावाहनेनादिकोपिना श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलञ्जक्षयिदं चक्षयिदं कृष्णं देवि केसरिनाथदः चुकोपदैत्याधिपतिः शुम्भः प्रस्फुरिदादरः आज्ञापयामास च तौ चण्डमुण्डो महासुरौ हे चण्ड हे मुण्डबलैर्बहुभिपरिवादिदौ तत्र गच्छदगत्वा च सा समानीयतां लघु केशाश्वाकृष्य बद्ध्वा वा यदि वा संशयो युधि तदा शेषायुधैः सर्वैरसुरैर्विनिहन्यतां तस्यां हतायां दुष्टायां सिंहे च विनिपादिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामदाम्बिकाम् इति श्रीमार्कण्डेयपुराणे देवीमाहात्म्ये धूम्रलोजनपदो नाम षष्ठोऽध्यायः सप्तमोऽध्यायः चण्डमुण्डासुरवधः ऋषिरुवाच आज्ञपदास्ते तदो दैत्यश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेत ययुरभ्युद्यतायुधाः ददृशुस्ते तदा देवी मी श्रद्धा सां व्यवस्थिता सिंहस्योपरिशैलेन्द्रशृङ्गे महदिकाञ्जने ते दृष्ट्वा तां समाधातुमुद्यमं चक्रुरुद्यताः आकृष्टचापासिधरास्तदान्ये तल्समीपगाः तद कोपं चकारोश्चैरम्बिका प्रति कोपेन चास्या वदनं मषीवर्णमभूतता भृगुडीकुटिला तस्य ललाडफलकादृतं काळीकराळवदना विनिष्क्रान्तासिपाशिनी विचित्रघड्वाङ्गधरा नरमाला विभूषणा द्विभिचर्म परिधाना शुष्कमांसाधिभैरवा अधिविस्तार वदना जिह्वालनभीषण निमग्ना रक्तनयना नादापूरिदधिगा सा वेगेनाभिपतिद गाधयन्दीमहासुरान् त्र सुरारीणामभक्षय तद्बलं पार्ष्णिग्राहाङ्कुशग्राहि योधघण्टासमन्वितान् समाधायैकहस्तेन मुखे चिक्षेपवारणान् तथैव योधं तुरगैरथं सारथिना सह निक्षिप् क्त्रे भैरवम् एकं जग्राहकेशेषु ग्रीवायामदचापरम् पादेनाक्रम्य चैवान्यमुरसान्यमबोधयत् तैर्मुक्तानि च शस्त्राणि महास्त्राणि तदा सुरैः मुघेन जग्राहरुषा बलिनां तद्बलं सर्वमसुराणां दुरात्मनां मम एर्दा भक्षयश्चान्या तन्यांश्चा ताडयत्तदा असिनानि हदा केचित् केचिद्घड्वाङ्गदाडिताः जग्मुर्विनाशमसुरा दन्दाग्राभिहदास्तदा क्षणेन तद्बलं सर्वमसुराणां निपातितं दृष्ट्वा चण्डोऽभिरुद्रावतां काळीं मदीभीषणां चरवर्षैर्महाभीमैर्भीमा तां महासुरः चाधयामासचक्रैश्च मुण्डक्षिप्त्यैः सहस्रशः तानि चक्राण्यनेकानि विशमानानि तन्मुखं भयुर्यदार्कबिम्बानि सुबहूनि घनोदरं ततो जहासादिरुषा भीमं भैरवनादिनी काळी कराळवक्त्रान्तर्दुर्धर्शदशनोज्ज्वला च महासिंहम् देवी चण्डमधावदा गृहीत्वा चास्य केशेषु शिरस्तेनासि नाश्चिनद् अधमुण्डोऽभ्यधावतां दृष्ट्वा चण्डं निपादितं तमभ्यपादयद्भूमौ सा गड्गाभिहदं मृषा हदशेषं तदः सैन्यं दृष्ट्वा चण्डं निपातितम् मुण्डश्च सुमहावीर्यं दिशो भेजे भयातुरं शिरश्चण्डस्य काली च गृहीत्वा मौण्डमेव च प्राहप्रचण्डाट्टः समिश्रमभेत्य चण्डिका मया तवात्रो बहृदौ चण्डमुण्डौ महापशु युद्धयज्ञे स्वयं शुम्भं निशुम्भं च हनिष्यसि त्रिशुर्वाच तावानिदौ तथा दृष्ट्वा चण्डमुण्डौ महासुरौ उवाचकाळीं कल्याणी लिदं चण्डिकावचः यस्माश्चण्डं च गृहीत्वा त्वमुपागता ചാമുണ്ടേ തോ ലോകഷ്യസി മാർക്കുരാണേ ദീ മഹാത്മ്യ ചണ്ടമുരവോ നമ സപ്തമോധ്യയ